वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकम् आसने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनय सुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं परता दिभिः परिवृतं रामं भजे श्यामलम् कस्तूरितिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतलगले वेणुं करकङ्कणं सर्वाङ्गे हरिचन्दनं चकलयन् कण्ठे च मुक्तावलिं गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणिः सरसिजानयने सरोजहस्ते धवलतरांशुकगन्धमाल्या शोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवन भूतिकरी प्रसीद मह्यम्।